स्वाहा गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं यकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तिकरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धिः सैषा गणेशविद्या कनकऋषिः ऋचिद्गायत्री छन्दः श्रीमहागणपतिर्देवता स्वाहा ओं गं गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथञ्जवरदं हस्तैर्बिभ्राणं मूषिकध्वजं रक्तनं मोदरं शूर्पसकर्णं रक्तवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानिकं विनन्देवं जगत्कारणमष्टकम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति नित्यं सुयोगी योगिनां वरस्वाहा ओं नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते परमोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा लक्ष्मीगणपतय इदन्नमः त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा कथं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तादु अवपरस्तादु अवोत्तरात्तादु अवदक्षिणात्तादु अवचोर्ध्वात्तादु अवाधरात्तादु सर्वतो मां पाहि पाहि समन्तात् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वञ्जन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं चेदं दत्त्वा जायते सर्वं चेदं दत्त्वस्तिष्ठति सर्वं चेदं द्वयर्गमेष्यति सर्वं जयति तन्त्वयप्रत्येति त्वं भूमिरापरणानि नामः स्वाहा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं स्वाहा त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं स्वाहा गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं यकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तिकरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धिः सैषा गणेशविद्या कनकऋषिः ऋचिद्गायत्री छन्दः श्रीमहागणपतिर्देवता स्वाहा ओं गं गणपतये नमः स्वाहा ओं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमङ्कुशं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं चेदन्तमत्तो जायते सर्वं चेदन्तमत्तस्तिष्ठति सर्वं चेदन्तविजर्गमेष्यति सर्वं चेदन्त्वयप्रत्येति त्वं भूमिरापरणानि नमः स्वाहा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं स्वाहा त्वं ब्रह्मा त्वं विष्णुस्त्वं धानयुक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुगं विनन्देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति नित्यं सुयोगी योगिनां वरस्वाहा ओं नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तनम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा कथं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तादु अवपरस्तादु अवोत्तरात्तादु अवदक्षिणात्तादु अवचोर्ध्वा